अथ चन्द्रकवचम्। ॐ अस्य श्रीचन्द्रकवचस्तोत्रमहामन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः सोमो देवता रं बीजं सं शक्तिः। ॐ कीलकं मम सोमग्रह प्रसादसिद्ध्यर्थे जपे विनियोगः। करन्यासः वाम अंगुष्ठाभ्यां नमः, वीं तर्जनीभ्यां नमः, ॐ मध्यमाभ्यां नमः, वैं अनामिकाभ्यां नमः, ॐ कनिष्ठिकाभ्यां नमः, वः करतलकरपृष्ठाभ्यां नमः। अंगन्यासः वां हृदयाय नमः, वीं शिरसे स्वाहा, ॐ शिखायै वषट्, वैं कवचाय हुं, ॐ नेत्रत्रयाय वौषट्, वः अस्त्राय फट्, भूर्भुवः सुवरोमिति दिग्बन्धः। ध्यानम् सोमं द्विभुजपद्मं च मुक्ताभरणभूषणं श्वेताश्वरथमारूढं मेरुं चैव प्रदक्षिणं शुभ्रं चतुर्भुजं देवं केयूरमकुटोज्ज्वलं वासुदेवस्य नयनं शङ्करस्य च भूषणम् एवं ध्यात्वा जपेन्नित्यं चन्द्रस्य कवचं मुदा। अथ कवचम्। शशी पातु शिरो देशे, फालं पातु कलानिधिः, चक्षुषी चन्द्रमाः पातु, श्रुतिं पातु कलात्मकः, घ्राणं पक्षकरः पातु, मुखं कुमुदबान्धवः, सोमः करोतु मे पातु, स्कन्धो पातु सुधात्मकः, ऊरू मे त्रिजनिः पातु, मध्यं पातु निशाकरः, कटिं सुधाकरः पातु, पातूरुशशलाञ्छनः, मृगाङ्को जानुनी पातु, जङ्घे पात्वमृताब्धिजः, पादो हिमकरः पातु, पातु चन्द्रोऽखिलं वपुः। अथ फलश्रुतिः। एतद्धि कवचं पुण्यं भुक्तिमुक्तिप्रदायकं, यः पठेत् शृणुयाद्वापि सर्वत्र विजयी भवेत्। इति श्रीब्रह्मवैवर्ते महापुराणे उत्तरखण्डे चन्द्रकवचं सम्पूर्णम्।